सुष्टुभागं सस्तनूभिः कृषेम देवयुतं यदायुः स्वस्ति न इन्द्रो वृद्रश्च देवयुतं यदायुः स्वस्ति न इन्द्रो वृद्रष्टवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु शान्ति शान्ति शान्तिः प्रत्यक्षं तत्त्वमस्यः त्वम् आनन्दमयः त्वं ब्रह्ममयः सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वचित्त्वयि प्रत्येति भूमिरापो नलो निलो नभः त्वं चत्वारिवाक्पदानि धारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् स्वारपरतलः अर्धेन्दुलसितं स्वरूपं पूर्वरूपं कारो मध्यमरूपं स्वारशान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं गीतासन्धिः ऐषा गणेशविद्या गणकऋषिः निश्चद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् चतुर्हस्तं पाशमङ्कुशधारिणम् चतुरदं हस्तेर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं दानुलिप्ताङ्गं रक्तपुष्पे सपूजितं भक्तानुकम्मिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादो प्रकृते पुरुषात् परम् नित्यं योगी योगिनां वरः नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः अवक्तारम् शिष्यम् अवपश्चात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोदरात् सर्वतो मां पान्मकारो शान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धि त्रिचन्द्रः पतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि गणेशविद्या गणकरङ्गणपतये नमः विद्महे Thank you.
नरः ॐ नमः पार्वतीपते हर हर महादेव महाराज की Thank you.